श्री रेणुका अष्टोत्तरशतनामस्तोत्रं ध्यानं ध्यायेन्नित्यमपूर्ववेशलितां कन्दर्पलावण्यदां देवीं देवगणैर्युपास्यचरणां विराजित लीलाविग्रहिणीं विराजितभुजां स्वच्छन्द्रहासादिभिर्भक्तानन्दविधायिनीं प्रमुदितां नित्योत्सवां रेणुकां स्तोत्रं जगदम्बा जगद्वन्द्या महाशक्तिर्महेश्वरी महादेवी महाकाली महालक्ष्मी सरस्वती महावीरा महारात्री कालरात्रिश्च कालिका सिद्धविद्या राममाता शिवा शान्ता ऋषिप्रिया नारायणी जगन्माता जगद्बीजा जगत्प्रभा चन्द्रिका चन्द्रचूडा चन्द्रायुधधरा शुभा भ्रमराम्बा तथानन्दा रेणुका मृत्युनाशिनी दुर्गमा दुर्लभा गौरी दुर्गभर्गकुटुम्बिनी कात्यायनी महामाता रुद्राणी चाम्बिका सती कल्पवृक्षा कामधेनुः चिन्तामणिरूपधारिणी सिद्धाचलवासिनी च सिद्धबृन्दसुशोभिणि ज्वालामुखी ज्वलकान्ता ज्वालाप्रज्वलरूपिणी अजा पिनाकिनी भद्रा विजया विजयोत्सवा कुष्ठरोगहरा दीप्ता दुष्टसुरगर्वमर्दिनी सिद्धिदा बुद्धिदा शुद्धा नित्या नित्या तपः प्रिया निराधारा निराकारा निर्मया च शुभप्रदा अपर्णा चान्नपूर्णा च चा, पूर्णचन्द्रनिभानना कृपाकरा खड्गहस्ता छिन्नहस्ता चिदम्बरा चामुण्डी चण्डिकानन्ता नन्ता रत्नाभरणभूषिता विशालाक्षी च कामाक्षी मीनाक्षी मोक्षदायिनी सावित्री चैव सौमित्री सुधासद्भक्तरक्षिणी शान्तिश्च शान्त्यतीता च शान्तातीतरातथा जमदग्नितमोहन्त्री धर्मार्थकाममोक्षदा कामदा कामजननी मातृका सूर्यकान्ति मन्त्रसिद्धिर्महातेजा मातृमण्डलवल्लभा रेणुतनया भवानी रौद्ररूपिणी तुष्टिदा पुष्टिदा चैव शाम्भवी सर्वमङ्गला एतदष्टोत्तरशतनामस्तोत्रं पठेत् सदा सर्वसम्पत्करं दिव्यं सर्वाभीष्टफलप्रदम् अष्टसिद्धियुतं चैव सर्वपापनिवारणम् इति श्रीशाण्डिल्यमहर्षिविरचित श्रीरेणुकादेव्याष्टोत्तरशतनामावळीः